भवत्पादाम्बुजध्यानात् तरन्ति भवसागरम् यस्य नामावली ध्यानात् दुर्लभं सुलभं भवेत् तस्य वीरगुरोर्बोधः कुरुतात् पापसंक्षयम् विश्वरूपधरं विज्ञं वीरब्रह्मेन्द्रमक्षरम् यस्मरेन्मनसा वाचा कर्मणा स हि पंडितः पारमार्थिकरूपाय परिपूतमहात्मने गोविन्दा प्राणनाथाय ब्रह्मणे ते नमो नमः। नमः कल्याणकारुण्यगुणसंवर्धितात्मने नमः परहितार्थाय ब्रह्मेन्द्राय नमो नमः। सप्ताश्ववद्भासुरलक्षणस्त्वं हिमाद्रिवन्नित्यविनिश्चलस्त्वम् इतीरयन्ति श्रुतिशास्त्रधीराः ब्रह्मेन्द्रयोगीन्द्र नमो नमस्ते। त्वमेव ब्रह्मेश मुकुन्दरूपकः त्वमेव सर्गप्रतिसर्गमूलकः त्वमेव निर्वाणपथप्रवक्ते त्येवं स्तुवन्ति वरवीरगुरो भवन्तम्। संसारमोहपरिवर्जितशिष्यवर्गाः दुःखातिरेकपरिवर्जितभक्तवर्याः युष्मत्पदाम्बुरुहयुग्मदिदृक्षमाणाः द्वारिस्थिताः करुणया गुरुदेव पश्य। अरक्षितं तामसदुर्गुणान्वितं परम्पराप्राप्तमहाघदूषितं सरागसंसारदवाग्निमध्यगं क्षमस्व मामादरपूर्वकं प्रभो। परपीडितजातिविमोचनधिह्वरयोगिजनार्चितदिव्यगुण सकलान्ध्रमहाजनकल्पतरो श्रुतिधर्मनिरूपकपालय मां मतमत्तगजाङ्कुशपालय मां।